सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् रामकृष्णपरमहंसः तीर्थयात्रार्थं प्रस्थितः। तेन सह दक्षिणेश्वरमन्दिरस्य प्रबन्धकः मथुराबाबुः अन्ये केचन च आसन्। तीर्थयात्रां कुर्वन्तः ते देवघरप्रदेशं प्राप्तवन्तः। तस्मिन् काले तस्मिन् प्रदेशे महान् क्षामः प्रसृतः आसीत्। आहाराभावकारणतः जनाः महत् कष्टम् अनुभवन्तः आसन्। तत्रापि सन्थालजातीयाः वनवासिनः नितरां कष्टग्रस्ताः आसन्। भोक्तुम् अन्नं धर्तुं वस्त्रं च अप्राप्नुवन्तः ते किंकर्तव्यविमूढाः आसन्। तेषु बहवः मरणं प्राप्नुवन्ति स्म। ये जीवेयुः ते अपि अस्थिमात्रकायाः दृश्यन्ते स्म। तेषाम् एषा दुरवस्था रामकृष्णवर्यस्य हृदये महतीं पीडाम् अजनयत्। जनेषु एवं कष्टम् अनुभवत्सु अहं तीर्थयात्रां करोमि यत् तत् कथम् औचित्यम् आवहेत् इति अचिन्तयत् सः। अतः सः मथुराबाबुम् आहूय अवदत्, महोदय, एतेषां कष्टस्य निवारणाय अस्माभिः किमपि करणीयं ननु इति। भवता यदुच्यते तत् सत्यमेव, किन्तु अत्र ये कष्टग्रस्ताः सन्ति तेषां संख्या न हि अल्पा। एतेषां कष्टस्य निवारणाय तु महत् धनम् अपेक्षितम्। तीर्थयात्रा इतोपि दीर्घा अस्ति अपि। तस्याः अनुवर्तनाय अपि महान् व्यवः करणीयः अस्माभिः। अतः एतस्मिन् कार्ये हस्तस्य प्रसारणम् अशक्यम् इति भाति, मथुराबाबुः अवदत्। अशक्यं कार्यं किमपि नास्ति। यदि इच्छा अस्ति तर्हि सर्वं साधयितुं शक्येत एव। अपारः धनराशिः आवश्यकः एतस्य निमित्तम्। एते क्षामग्रस्ताः वनवासिनः अपि जगदम्बायाः सन्तानाः एव। एतेषु एवम् आहाराद्यभावम् अनुभवत्सु अहं कथं वा तीर्थयात्रां कुर्याम्? तीर्थयात्रायाः अनुवर्तनं मास्तु। ततः यद्धनं रक्षितं भवेत् तद् एतेषां निमित्तं व्ययीकरवाम। धनवतां सम्पर्कं कृत्वा एतेषां निमित्तं धनं सङ्गृह्य कथमपि एतेषां कष्टं निवारणीयम्। रामकृष्णवर्यः स्वनिर्णये दृढः आसीत्। अतः मथुराबाबुवर्येण क्षामग्रस्तानां कष्टस्य निवारणाय प्रयासः करणीयः एव अभवत्। वनवासिनां निमित्तम् आहारव्यवस्था, वस्त्रादिव्यवस्था च यथायोग्यं परिकल्पिता तेन। एतदनन्तरमेव रामकृष्णवर्यः तीर्थयात्रायाः अनुवर्तने स्वस्य अङ्गीकारं सूचितवान्।